श्रीमद् रामायणे सुन्दरकाण्डे एकविंशः सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः। दुःखार्ता रुदती सीता वेपमाना तपस्विनी, चिन्तयन्ती वरारोहा पतिं येव पतिव्रता। तृणं मन्दरतः कृत्वा प्रत्युवाच शुचिस्मिता, निवर्तय मनोमत्तः स्वजने क्रियतां मनः। न मां प्रार्थयितुं युक्तं सुसिद्धिम् इव पापकृत्, अकार्यं न मया कार्यम् एकपत्न्या विगर्हितं। कुलं सम्प्राप्तया पुण्यं कुले महति जातया। एवमुक्त्वा तु वैदेही रावणं तं यशस्विनी, राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत्। नाहमोपैकी भार्या परभार्या सती तव, साधु धर्मम् अवेक्षस्व साधु व्रतं चर। यथा तव तथान्येषां दारारक्षा निशाचर। आत्मानम् उपमां कृत्वा स्वेषु दारेषु रम्यताम्, अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियं। नयन्ति निकृतिप्रज्ञं परदारापराभवम्, इह सन्तो न वासन्ति सतो वा नानुवर्तसे। तथा हि विपरीता ते बुद्धिराचारवर्जिता, वचो मिथ्या प्रणीतात्मा पत्यमुक्तं विचक्षणैः। राक्षसानाम् अभावाय त्वं वा न प्रतिबत्स्यसे, अकृतात्मानमासाद्य राजानमनये रतं। समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च, तथेयं त्वां समासाद्य लङ्का रत्नौघसङ्कुला। अपराधात्तवैकस्य न चिराद् विनशिष्यति, स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः। अभिनन्दन्ति भूतानि विनाशे पापकर्मणः, एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः। तिष्ठैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः, शक्या लोभयितुं नाहम् ऐश्वर्येण धनेन वा। अनन्या राघवेनाहं भास्करेण प्रभायता, उपदाय भुजं तस्य लोकनाथस्य सत्कृतं। कथं नामोपदास्यामि भुजम् अन्यस्य कस्यचित्, अहमोपैकी भार्या तस्यैव वसुधापतेः। व्रतस्नातस्य विप्रस्य विद्येव विदितात्मनः, साधु रावण रामेण मां समानय दुःखिता। वने वासितया सार्धं करेण्वेव गजाधिपं, मित्रमौपैकं कर्तुं रामस्थानं परीप्सता। वधं चानिच्छता घोरं त्वयासौ पुरुषर्षभः, विदितः स हि धर्मज्ञः शरणागतवत्सलः। तेन मैत्री भवतु ते यदि जीवितुमिच्छसि, प्रसादयस्व त्वं चैनं शरणागतवत्सलं। मां चास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि, एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघूत्तमे। अन्यथा त्वं हि कुर्वाणो वधं प्राप्स्यसि रावण। वर्जयेत् वज्रमुत्सृष्टं वर्जयेतन्तकशिरं
त्वद्विधं तु न संक्रुद्धो लोकनाथः स राघवः। रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं शतक्रतुविसृष्टस्य निर्घोषम् अशनेरिव। इह शीघ्रं सुपर्वाणो ज्वलितास्या इवोरगाः इषवो निपतिष्यन्ति रामलक्ष्मणलक्षणाः। रक्षांसि परिनिघ्नन्तः पुर्यामस्यां समन्ततः असम्पातं करिष्यन्ति पदन्तः कङ्कवाससः। राक्षसेन्द्रमहासर्पान् स रामगरुडो महान् उद्धरिष्यति वेगेन वैनतेय इवोरगान्। अपनेष्यति मां भर्ता त्वद्दः शीघ्रम् अरिन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्तिरिभिरिवक्रमैः। जनस्थाने हतस्थाने निहते रक्षसां बले अशक्तेन त्वया रक्षः कृतं येदत् असाधु वै। आश्रमं तु धयोशून्यं प्रविश्य नरसिंहयोः गोचरं गतयोर्भ्रात्रोः अपनीता त्वया धम। न हि गन्धमुपाग्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं शुनाशार्दूलयोरिव। तस्य ते विग्रहे ताभ्यां युगग्रहणमस्थिरं वृत्रस्येवेन्द्रबाहुभ्यां बाहोरेकस्य निग्रहः। क्षिप्रं तव सनाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्यः प्राणानादास्यते शरैः। गिरिं कुबेरस्य गतो तवालयं सभां गतो वा वरुणस्य राज्ञः असंशयं दाशरथेर्न मोक्ष्यसे महाद्रुमः कालहतोषणेरिव। इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे 21 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।